चित्रकं रमणीकं सिंहासनं कल्पितं स्नानं जाह्नवीवारिणां गणपते पीताम्बरं गृह्यतां कण्ठे मौक्तिकमालिका श्रुतियुगे द्वे धारिते कुण्डले नानारत्नविराजितो रविविभा युक्तः किरीटः शिरे भाले चर्चितकेशरं मृगमदामोदाङ्कितं चन्दनं नानावृक्षसमुद्भवं सुकुसुमं मान्दारदुर्वाशमीः गुग्गुल्लोद्भवधूपकं विरचितं दीपं त्वदग्रे स्थितं भक्षं मोदकसंयुतं गणपते क्षीरोदनं गृह्यतां ताम्बूलं मनसा मया विरचितं जम्बूफलं दक्षिणां साष्टाङ्गं प्रणतोऽस्मि ते मम कृतां पूजां गृहाण प्रभो मे कामः सततं तवार्चनविधौ बुद्धिस्तवालिङ्गने स्वेच्छा ते मुखदर्शने गणपते भक्तिस्तु पादाम्बुजे माता गणेशश्च पिता गणेशो भ्राता गणेशश्च सखा गणेशः विद्या गणेशो द्रविणं गणेशः स्वामी गणेशः शरणं गणेशः इतो गणेशः परतो गणेशः यतो यतो यामि ततो गणेशः गणेशदेवादपरं न किञ्चित् तस्मात् गणेशं शरणं प्रपद्ये. गणपती बाप्पा मोरया, मंगलमूर्ती.